देतो। तो गाडी थोई। टिक्की पाणी दिलं। କ'ଣ ହବ? ହୁଁ। କ'ଣ କଲୁ? ଦେଲି ବା ସଜାଡ଼ିଲି। ସେଟା କ'ଣ ମିଳିବ ଜୁମ୍ରୁ? ନେ, କାଟି ବସ। ମୁଁ ଗୋଟେ ଫଳ ସଜାଡ଼ି, ତୁ ଗୋଟେ ଫଳ। କ'ଣ ସେଟା ଏଠି ପଡ଼ିଛି ବା? ତୁ ଆଉ ନା, ତମେ ଜାଣିଛ ତ? ମଙ୍ଗଳଂ ପୁଣ୍ଡରୀକାକ୍ଷ ମଙ୍ଗଳଂ ଗରୁଡ଼ଧ୍ୱଜଃ ସ୍ମରନ୍ତେ ସାଧବ ନିତ୍ୟ ସର୍ବକାର୍ଯ୍ୟେଷୁ ମାଧବ, ସର୍ବକାର୍ଯ୍ୟେଷୁ ମାଧବ। ଓଁ ଅପବିତ୍ରଂ ପବିତ୍ର ବା ସର୍ବବସ୍ତଂ ଗତ ବ୍ୟାଜ ପୁଣ୍ଡରୀକାକ୍ଷଂ ସବାଭ୍ୟಂ ମନ୍ତ୍ର ଶୁଚି ପାପହಂ ପାପ କର୍ମହಂ ପାପାତ୍ମା। ଶ୍ରୀମତୀ ଓಂ ବିଭାସିନ୍ନାମ ସଦ୍ୟ ଦିବସେ ଭୂର୍ଭସ୍ୱଃ କାଶ୍ୟପତି ନାନା ଗୋତ୍ର ନାନା ଶାଖା ହାତରେ ଭଜିଦିଅ। ଓಂ ଗନ୍ଧାଦ୍ୱାରଂ ଦୁରଦସ୍ୟ ନିତ୍ୟ ପୁଷ୍ପଂ କରିଷଣୀଶ୍ୱରୀः ସର୍ବଭୂତାନାं त्वामि हुयं हुयं श्रियः। ନମସ୍କାର କର। ଶ୍ରୀମନ ଶ୍ରୀ ଗଣାଧିପତये ନମଃ। ଉମା ମହେଶ୍ୱରାଭ୍ୟ ନମଃ। ସଚି ପୁରନ୍ଦ୍ରାଭ୍ୟ ନମଃ। ବାଣୀ ହିରଣ୍ୟଗର୍ଭାଭ୍ୟ ନମଃ। ସ୍ଥାନ ଦେବତାଭ୍ୟ ନମଃ। କର୍ମଦେବତାଭ୍ୟ ନମଃ। ଇଷ୍ଟଦେବତାଭ୍ୟ ନମଃ। କୁଳଦେବତାଭ୍ୟ ନମଃ। ସମ୍ମୁଖେ ଗଣପତये ନମୋ ନମଃ। ଓಂ ଭୂରାଶି ଭୂମିରାଶି ଦିତିରାଶି ବିଶ୍ୱସ୍ୟ ଭୁବନସ୍ୟ ପୃଥିବୀୟସ୍ୟ ପୃଥିବୀ ପୁନରୁଜାହା ନିବସಂ ସମୟାତ୍ତ ନିମନ୍ତ୍ରଣୀୟା ନିମିତ୍ତାସ୍ନୋः ପ୍ରତ୍ୟଘାରେ ସୌତ ପରିସତ ବ୍ରହ୍ମବାଦ ଭବିତମୟାତ ପୂଜା କର୍ମଣେः କଣ୍ଡତ କଣ୍ଡତ ପରନ୍ତୁ ପୁରୁଷ ପୁରୁଷୋତ୍ତରୀୟ ସହସ୍ର ସଦା ନିଜ ନିବାସ ପରିମିତା କଳସାର୍ଥ ଘଟ ପୂଜିତ ଦେବତାଭ୍ୟ ବସ୍ତ୍ର ଉପବସ୍ତ୍ର ସମର୍ପୟାମି। ଓಂ ଭୂରସ୍ଥ ସିନ୍ଦୁର ଏବଂ ପ୍ରାଧିନେ ସୁବାଦିତମପବିତ ପତମନ୍ତି ଜିହ୍ବା ଗନ୍ଧାଦ୍ୱାରଂ ଦୁରଦସ୍ୟ ନିତ୍ୟ ପୁଷ୍ପଂ ଈଶ୍ୱରୀ ସର୍ବଭୂତାନାः त्वामि हुयं हुयं श्रियः। ॐ भूर्वस्वः गणपतये नमः। गणपते मा भयुत्नागच्छः। ॐ भूर्वस्व वरुणाय नमः। वरुणाय मा भयुत्नागच्छः। ॐ भूर्वस्व आदित्यदिनवगृहीव नमो मा भयुत्नागच्छः। इन्द्रादिदशैपाळिभ्यो नमो मा भयुत्नागच्छः। ग्रामदेवताय नमो मा भयुत्नागच्छः। गणेशोध्यानकरावाहयेतं गणनाथ देवो भजामि रुद्र सहितं च सिद्ध्याः। प्रभु विघ्न विनाशन गणेशाय आवाहन पुष्पं समर्पय। प्रभु आवाहन हस्तापन सन्निधान सन्निबोधन सकलीकरण हृदय नम श्री श्री साधिका कवचाहन त्रावगुन्धम धेनुमुद्रामति महामुद्रा परिमितिकराणि कलशस्य मुखे विष्णु कण्ठे विष्णु प्रकोस्थिता अधोसैव स्थित ब्रह्मा मध्ये मातृगणा स्थितः मुखौ च सागरा सप्तम सप्तदीपास्तमेतनि उदरे सप्ततीर्थानि चिन्तयित्वां प्रपूजयते घटस्तां स्थिं स्थिरोः। ओं गणनात्वं गणपति हवामहे गृणात्वं गृहपति हवामहे निधिनात्वं निधिपति वामसं। ओं गणपतये आसनं नमः। पादे पदासनं नमः। ओं भूर्भुवस्व वरुणाय आसनं नमः। पादे पदासनं नमः। ओं भूर्भुवस्वः आदित्यनमः आसनं नमः। पादे पदासनं नमः। ओं भूर्भुवस्व इन्द्रादि दशदीपाळिभ्यो आसनं नमः। पादे पदासनं नमः। ओं भूर्भुवस्व ग्रामदेवताय आसनं नमः। पादे पदासनं नमः। ओं भूर्भुवस्व गणपतये अर्घ्यं स्वाहा वरुणाय अर्घ्यं स्वाहा आदित्यनमः अर्घ्यं इन्द्रादि दशदीपाळिभ्यो अर्घ्यं स्वाहा ग्रामदेवताय अर्घ्यं स्वाहा अर्घ्यास्य पृथ्वी आत्मनियं स्वाहा। ओं भूर्भुवस्व गणपतये गन्धं नमः पुष्पं भूषतः। ओं भूर्भुवस्व वरुणाय गन्धं नमः पुष्पं भूषतः। ओं भूर्भुवस्व आदित्यदिनमग्रीव गन्धं नमः पुष्पं भूषतः। इन्द्रादि दशदीपाळिभ्यो गन्धं नमः पुष्पं भूषतः। ग्रामदेवताय गन्धं नमः पुष्पं भूषतः। धूपदीप संस्कार वीक्षण प्रकरणस्थैवं धर्मुद्रा महामुद्रा परिमितिकराणिः। ओं सुप्रकाश महादीपो सर्वत्र दिग्दीपः सर्वत्र गिरिराज्योति दीपाभ्यं दीपधूपाभ्यं आत्मनियं। ओं भूरस्थ वनस्पति वसुविद्या गन्धाभ्यां समनोहर मया निमित्तं भगवान्। आत्मनियं। अवगुण्ठन धेनुमुद्रा मुद्रि महामुद्रा परिमितिकराणेः। ॐ धर्माय नमः, ज्ञानाय नमः, वैराग्याय नमः, ऐश्वर्याय नमः, ब्राह्मणाय नमः, महालक्ष्मीय नमः। ॐ गणसात्विक घटपूजोदाभ्य ॐ दीपो स्वाहा दीपं स्वाहा दीपो स्वाहा। ॐ गुणस्वैव अमृतो महादुर्गमधुसुधा। ॐ गणाय पाराय पाराय धनाय सोमाय स्वाहा। नैदातपति आत्मनो सदाय देहि यशो देहि स्वं देहि त्वमेव च। पुत्र पुत्रं पुत्रं यस्य रविन्दा मेघासिन्धुलोकपरप्रदः शङ्कर पद्मजो विश्वनन्दनं सर्वदाः। नतरमिन्द्रमितारविन्दं हरि हरि सुहवसुरविन्दम यामि सद्गुरुगीतमिन्दं सुतरातस्मिपाणिः। ॐ स्थाने सन्निपसभ्यं रूपसभ्यं प्रदायिनीः स्थानकाम्यप्रद देवी सदा मङ्गलकारिणी ग्रामदेवतायै। नमस्कार करो नमः गणेश विघ्नेश गिरिजानन्दनं प्रभु प्रभु मम विघ्न विनाशाय श्रीगणाधिपतये नमः। ॐ श्रीगणाधिपतये नमः। हस्ते पुष्पाकृतं तथा व्यगेश वामहात्रे दत्त्वाः दक्षिण शिवर्णं चतुर्भुज प्रसन्न वदन ध्याय सर्वविघ्नोपशान्तये स्मृत सकल कल्याणं भाजं जते पुरुषोत्तम भजामि श्री हरि शङ्खचक्र गदा पाणि द्वारका निरायच्युत गोविन्द पुनरिकाक्ष रक्षमं शरणागत। ॐ विष्णु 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 पुनः विशिष्ट भारत भूप्रदेशे शङ्खकेत्रे पुरुषोत्तम केत्रे सरला पीठे अनन्त बीजमन्त शक्ति बुद्धि विद्लका कृष्ण मन्त्र विष्णु कर्तवस्मि श्री विष्णु सर्वेभ्यः सह। ॐ हुरसः वसिष्ठगोत्र श्रीमतिः ॐ विवासिनी नामस्य अद्य दिवसे ॐ नागस्य गोत्र कनकलता ॐ नागस्य अद्य दिवसे धर्मराजा पूजा सहित तथा कलश पूजा वरुण पूजा स्वस्तिवाद सहित नमो भगवत् श्री वासुदेवाय। ॐ वासुदेवताभ्यो पूजा कायिक मानसिक वाचसिक संसर्गिक धनधान्य गोपलविवाद शरीरारगत नमः भगवत् विष्णोः। ॐ धर्मराजा कृपालाभर्ति तथा व्यगेश पूजा संकल्पं करिष्ये पूजा संकल्पं करिष्ये गतधनि जघण्टा जघण्टा भूमि सस्ता भूतमेतमसाला सतसला सरिसृपा अपसभ्य कर्म्य वाम गुरुभ्यो नमः परपर गुरुभ्यो नमः परमेष्टि गुरुभ्यो नमः समुखे क्षेत्रपालाय नमः ऊर्ध्वे अनन्ताय नमः समुखे तथा धर्मराजाय नमो नमः। ॐ गुरस्वः ॐ गङ्गे नमः एतद्गन्धपुष्पे नमः ॐ जमुने नमः एतद्गन्धपुष्पे नमः ॐ गोदावरी गङ्गे च जमुने च गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलस्मिन् सन्निभव। ॐ जलबिम्बाय विद्महे मीनरूपाय वसतः द्रौपदी माल्यार्थे माल्य पुष्पाणि सन्तुष्टां वरदो भवः। ॐ हुरस्व बीज संस्कारः आगे पणाओ वीक्षणः प्रक्षणस्तैवं दाडमजापगुण्ठन धेनुमुद्रां महामुद्रा परिमितिकराणि। ॐ धर्माय नमः, ज्ञानाय नमः, वैराग्याय नमः, ऐश्वर्याय नमः, ब्राह्मणाय नमः, महालक्ष्मी देवी नमो नमः। ॐ हुरस्वः सूर्यपुत्र नमस्तभ्यं नमस्ते। ॐ ॐ प्राणाय स्वाहा, अपानाय स्वाहा, अपानाय स्वाहा, उदानाय स्वाहा, ॐ सुमनाय स्वाहा। तळे रख अमृत अमृत उपहार से अमृत अमृत मुदा पदर्श्य जलधार दत्त्वा मुख पोषण पदर्श्य पुनर्वारि गन्धेन कर पुष्टि विधाय। ॐ वामेन घण्टा जलते धर्मराज नमस्तुभ्यं नमस्ते सीताय च स्वयं ते विष्णवे नमः नमो नारायणाय नमो नमः। नमस्कार कर मन्त्रहीन क्रियाहीन भक्तिहीन सुरेश्वर तत्पादपूजितं मया देव क्षमस्व परमेश्वर। गतं पाप गतं दुःख गतं दारिद्र्यस्तमेव च आगन्ता सुख सम्पत्ति प्रभूतं तव दर्शनात्। धर्मराज नमस्तुभ्यं नमस्ते नमस्ते आय। ବିଡ଼ିଆ ପାନ ଦିଟା ଆସିବ ମାରେ ଯା। ଦେବୀ ବ୍ରାହ୍ମଣୀ ବାଟ ଚାହିଁଥିଲା ନଦୀ ଫିଟାଇ ରହିଲା। ଏ ନଦୀକୁ ଯାଇ ସ୍ନାନ ସାରି ନିର୍ଜନ ବସିଲା ସୁନ୍ଦରୀ ନାନା ପ୍ରକାର ପିଠା କଲା ଗନ୍ଧ ଚନ୍ଦନ ସଜାଡ଼ିଲା। ଏମନ୍ତେ କରୁ କରୁ ନାରୀ ପ୍ରବେଶ ହୋଇଲା ତିମିରି ଓଷା ସାମଗ୍ରୀ କରି ସଜ ଚାଙ୍ଗୁଡ଼ି ଗୋଟାକରେ ଭରି ଅବଳା କରି 5 7 ମନସ୍ତେ ମିଳିଲେ ଦୁରିତ ଯଥାବିଧିରେ। ହେଲାଣି ଏଇଟା କଣ୍ଟେଷ୍ଟ ହେଇନି ଆରମ୍ଭ ହବ ଏବେ। ଠାକୁର ବିସର୍ଜନ ହେଇନାହାନ୍ତି କେମିତି ହବ? ବସ, ହଁ, ଦିଅନ୍ତୁ। ଓಂ ଶ୍ରୀୟସ୍ତେ ଲକ୍ଷ୍ମୀପତ୍ନା ଅହୋରତ୍ନୀ ପାର୍ଶ୍ୱକ୍ଷେତ୍ରାଣୀ ରୂପମୈଶ୍ୱାଣୀ ସର୍ବଲୋକହମୈଶ୍ୱାଣୀ। ଓಂ ଅହୁରସ୍ୱ ଐଶ୍ୱଲକ୍ଷଣୀ ଭବ ସୌଭାଗ୍ୟବତୀ ଭବ ଯଶସ୍ୱୀ ଭବ ଦୀର୍ଘାୟୁ ଭବ ଚିରଞ୍ଜୀವಿ ଭବ। ଯା ବ୍ୟାଙ୍କ ବାଲାଙ୍କ ସ୍ତ୍ରୀ ତୋର ମୋର ଉଠା। ନମସ୍କାର କେମିତି କରୁଛୁ କ'ଣ କରୁଛୁ ଭିଡ଼ିଓ କରି ଛାଡ଼ି ଦେବୁ। ଏ ଦୀପରେ ଘିଅ ଅଛି, ଦୀପଟା ନେଇକିରି ଚଉରାରେ ଥୋଇଦିଅ। ତାଙ୍କ ବାଟ ଛାଡ଼ିଦେଲେ ସେ ଯିବେ ଗାଡ଼ି।